श्रीमद्भागवतम् 8வது स्कन्दम् 7வது अध्यायम्। अथ सप्तमोऽध्यायः। श्रीशुक उवाच ते नागराजमामन्त्र्य फलभागेन वासुकिं परिवीय गिरो तस्मिन् नेत्रम् अब्धिं मुदान्विताः। आरेभिरेषु संयत्ता अमृतार्थं कुरुद्वः हरिपुरस्तात् जगृहे पूर्वं देवास्ततो भवन्। तन्नैचैदैत्यपतयो महापुरुषचेष्टितं न गृह्णीमो वयं पुच्छं महैरङ्गममङ्गलम्। स्वाध्यायश्रुतसम्पन्ना प्रख्याता जन्मकर्मभिः इति तूष्णीं स्थितान् दैत्यान् विलोक्य पुरुषोत्तमः स्मयमानो विश्रुज्याग्रं पुच्छं जग्राहसामरः। कृतस्थानविभागास्त एवं कश्यपनन्दनाः ममन्तु परमायत्ता अमृतार्थं पयोनिधिम्। मत्यमानेर्नवेशोद्रिरनादारो ह्यपोविशत् ध्रियमाणोऽपि बलिभिर्गौरवात् पाण्डुनन्दन। ते सुनिर्विण्णमनसस्परिम्लानमुखश्रियः आसन् स्वपौरुषे नष्टे दैवेनाधिबलीयसा। विलोक्य विघ्नेशविधिं ततेश्वरो दुरन्तवीर्यो विदधाभिसन्धिः कृत्वा वपुकाचपमद्भुतं महत् प्रविश्यतोऽयं गिरिमुज्जहार। तमुत्थितं वीक्ष्य कुलाचलं पुनः समुत्थिता निर्मथितुं सुरासुराः ददार पृष्ठेन सलक्षयोजन प्रस्तारेणाद्वीप इवापरो महान्। सुरासुरेन्द्रैर्भुजवीर्यवेपितं परिभ्रमन्तं गिरिमङ्गपृष्ठतः बिभ्रतदावर्तनमादिकच्छपो मेनङ्गकण्डूयनम् अप्रमेय। तथा सुरानाविशदासुरेण रूपेण तेषां बलवीर्यमीरयन् उद्दीपयन् देवगणांश विष्णुः देवेन नागेन्द्रमबोधरूपः। उपर्यकेन्द्रं गिरिराडिवाण्य आक्रम्य हस्तेन सहस्रबाहुः तस्थौ दिवि ब्रह्म भवेन्द्रमुख्यरभिष्टुवद्भिः उपर्यदशात्मनि गोत्रनेत्रयोः परेण ते प्राविशता समेधिताः ममन्तुरपतिं तरसा मतोत्कटा महात्रिणाक्षोभितनक्रचक्रम्। अहीन्द्रसाहस्रकठोरदृङ्मुख श्वासाग्निधूमगतवर्चसोऽसुराः पौलोमकालेयबलिर्बलादयो दवाग्निदग्धा सरला इव भवन्। देवांशतश्वासशिखाहतप्रभान् धूम्राम्बरस्रग्वकञ्चुकाननान् समभ्यवर्षन् भगवद्वशाघना ववुः समुद्रोर्मि उपगूढवायवः। मत्यमाना तथा सिन्धो देवासुरवरुतपैः यदा सुधा न जायेत निर्ममन्था जितस्वयम्। मेघश्यामकनकपरिधि कर्णविद्योत विद्योन्मूर्ध्नि भ्राजद्विलुलितकचश्रद्धरो रक्तनेत्रः। जैत्रैर्दोर्भिर्जगदभयतैर्दन्तशुकं गृहीत्वा मध्नन्मध्ना प्रतिगिरिरिवा शोभताथोद्धृधात्री। निर्मत्यमाणादुदद्धेरभूद्विषं महोल्बणं हालहलाह्वमग्रतः सम्भ्रान्तम् ईनोत्मकराहि कच्छपात् तिमित्वी भग्राहतिमिङ्गिलाकुलात्।
तदुग्रवेगं दिशि दिशु पर्यधो विसर्पदुत्सर्पदसाह्यमप्रति भीता प्रजा दुद्रुरङ्गशेश्वरा अरक्ष्यमाणा शरणं सदाशिवम् विलोक्य तं देववरं त्रिलोक्या भवाय देव्याभिमतं मुनीनाम् आसीनमद्रावपवर्गहेतोस्तपोजुषाणां स्तुतिभिः प्रणेमो प्रजापतयवूचुः देवदेव महादेव भूतात्मन् भूतभावन त्राहि न शरणापन्नं त्रैलोक्यदहनाद्विषात् त्वमेक सर्वजगत ईश्वरो बन्धमोक्षयोः तं त्वामर्चन्ति कुशला प्रपन्नार्तिकरं गुरुम् गुणमय्या स्वशक्त्यास्य सर्गस्थित्यभ्ययान् विभो धत्से यदा स्वदृग्भूमन् ब्रह्म विष्णु शिवाभिधाम् त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनः नानाशक्तिभिराभातस्त्वमात्मा जगदीश्वरः त्वं शब्दयोनि जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालक्रतु सत्यमृतं च धर्मः त्वयक्षरं यत्रिवृतामनन्ति अग्निर्मुखं ते अखिल देवतात्मा क्षितिं विधुर्लोकभवाङ्घ्रिपङ्कजम् कालं गतिं दे किल देवतात्मनो दिशच्च कर्णो रसनं जलेशम् नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुंसि जलं स्मरेतः परावरात्माश्रयणं तवात्मा सोमो मनोद्योर्भगवन् चिरस्ते कुक्षिः समुद्रा गिरयोस्ति संगारो मानि सर्वौषधि विरुतस्ते छन्दांसि साक्षात् तव सप्तधातव स्त्रयीमयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेश यैस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्चिवाक्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थितिस्ते छायात्वधर्मोर्मिषु यैर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि शाक्यात्मनशास्त्रकृतस्तवेक्षा छन्दोमयो देवऋषिपुराणः न ते गिरित्रा किल लोकपाल विरिञ्च वैकुण्ठसुरेन्द्रगम्यं ज्योतिःपरं यत्र रजस्तमश्च सत्त्वं न यद्ब्रह्मनिरस्तभेदम् कामात्वरत्रिपुरकालगरात्यनेक भूतद्रुह क्षपयतस्तुतयेन तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्र वाग्निस्फुलिङ्गशिखया भसितं न वेद ये त्वात्मराम गुरुभिर्हृदि चिन्तिताङ्घ्रि द्वन्द्वं शरन्तमुमया तपसाभितप्तम् कथन्त उग्रपरुषं निरतं श्मशाने तेनो न मूतिमविधं स्तव हातलज्जाः तत्तस्य ते सदसतो परदस्परस्य नान्यस्वरूपगमने प्रभवन्ति भूम्नः ब्रह्मादय किमुत संस्तवेन वयं तु तत्सर्गसर्गविषया अभिशक्तिमात्रम् ये तत्परं प्रपश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते अव्यक्तकर्मणः श्रीशुक उवाच तद्वीक्ष्य व्यसनं तासां कृपया वृषपीडितः सर्वभूतसुहृद्देव इदमाह सतिं प्रियाम् शिव उवाच अहो बत भवान् एतत् प्रजानां पश्य वैशसं
क्षीरोदमतनोद्भूतात् कालकूटादुपस्थितम् आसां प्राणपरिप्सूणां विधेयम् अभयं हि मे एतावान् हि प्रभोरर्थो यद्धीनपरिपालनम् प्राणैस्वै प्राणिनः पान्ति साधवक्षणभङ्गुरैः बद्धवैरेषु भूतेषु मोहितेष्वात्ममायया पुंसकृपयतो भद्रे सर्वात्मा प्रीयते हरिः प्रीते हरो भगवती प्रियेऽहं सचराचरः तस्मादिदं घरं भुङ्क्ते प्रजानां स्वस्तिरस्तु मे। श्रीशुक उवाच एवमामन्त्र्य भगवान् भवानीं विश्वभावनः तद्विषं जग्दुमारेभे प्रभावन्यान्वमोदत ततः करतलीकृत्य व्यापी हालाहलं विषम् अभक्षयन् महादेव कृपया भूतभावनः तस्यापि दर्शयामास स्ववीर्यं जलकल्मषः यच्चकार गले नीलं तच्च साधोर्विभूषणम् ताप्यन्ते लोकतापेन साधव प्रायशो जनाः परमाराधनं दद्धि पुरुषस्याखिलात्मनः निशम्य कर्म तच्छम्भो देवदेवस्य मेडुषः प्रजादाक्षायणि ब्रह्मा वैकुण्ठस्य शशंसिरे प्रस्कन्नं पिबद पाणिर्यत् किञ्चिज्जगृहुः स्म तत् वृषिका हि विशोक्षध्यो दन्तशुकाश्च ये परे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथेन सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।